योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरम् सर्वलोकैकनाथम् सहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषतः युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मर्चन्तः प्राप्नुर्युर्मानवः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तु जन्म
कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वर विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरे
कीर्तनीयस्य केशवस्य महात्मनः नाम्नं सहस्रदिव्यनाम शेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमृत्रेह च मानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजः भक्तिमान् यः सदुत्थाय शुचिस्ताद्गतमानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलं श्रेयमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगद्युतिमान् बलरूपगुणान्युतः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत् बन्धनात् भयान्मुच्यते भीतस्तु मुच्येतापन्नापदः दुर्गण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायण सर्वपापविशुद्धात्मा जातिब्रह्म सनातनम् न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्थावमधीयानः श्रद्धाभक्तिसमन्वितः युज्यतात्मा सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च माश्चर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौसचन्द्रार्कनक्षत्रा खङ्दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सजाक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षत्रं क्षत्राज्ञ एव च सर्वगमनमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो
शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकानां व्याप्यभूतात्मा भुङ्क्ते विश्वभोगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेत् च इच्छत्पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरं अजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते जानति पराभवम् भजन्ति ये पुष्कराक्षं न ते जानति पराभवम् न ते जानति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रं संहितायां वैयासिक्याम् अनुशासनिके पर्वणि भीष्मयुधिष्ठिर